ॐ परमानन्दं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुं यहाँहरूलाई हार्दिक स्वागत छ। आज श्रीमद् भगवद गीताको 18औं अध्याय अथा अष्टादशोऽध्याय, यसलाई चाहिँ मोक्ष सन्यास योग भनिने रहेछ। सन्यासको अर्थ मोक्ष हो, मोक्षको अर्थ सन्यास हो। अर्जुन उवाच सन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्री भगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणः। काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणम्। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणम्। एतन्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं तममुत्तमम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चयं फलमुत्तमम्। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागस्तामसः परिकीर्तितः। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागस्तामसः परिकीर्तितः। दुःखमित्येव तत्कर्म कायक्लेशभयात् त्यजेत्। सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत्। सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव तत्कर्म नियतं क्रियते अर्जुन
संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न द्वेष्ट्या कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः नहि देहभृता शक्यं त्यक्तु कर्माण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते नहि देहभृतां शक्यं त्यक्तु कर्माण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित् अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो करणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणां पञ्चैतानि महाबाहो करणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारमात्मानं केवलं तु यः पश्यत्यकृत् बुद्धित्वान्न सपश्यति त्वान्न सपश्यति दुर्मति इला फिर दूरं अपश्यत्यकृतबुद्धित्वा अपश्यत्यकृतबुद्धित्वा न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमां लोकान् न हन्ति न निबध्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधा कर्म संग्रह ज्ञानं कर्मं च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं
अविभक्तं विभक्तेषु च ज्ञानं विद्धि सात्विकम् सर्वभूतेषु येनैकं भावमव्ययमीक्षते मीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु यज्ज्ञानं विद्धि पादसम् पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु यज्ज्ञानं विद्धि राजसम् यत्तु कृष्णवदेकस्मिन् कार्ये शक्तमहेतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदारितम् यत्तु कृष्णवदेकस्मिन् कार्ये शक्तमहेतुकम् अतत्त्वार्थवदल्पं च तामसमुदाहृतम् नियतं सङ्गरहितमरागत्वे सतः कृतम् अफलः प्रेप्सुना कर्म यत्तत् सात्विकमुच्यते अफलः प्रेप्सुना कर्मं यत्तत् सात्विकमुच्यते नियतं सङ्गरहित मरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म शाहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् यत्तु कामेप्सुना कर्म शाहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसा मनपेक्ष च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते अनुबन्धं क्षयं हिंसा मनपेक्ष च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नहं वादे धीर्त्युत्साहसमन्वितः सिद्धासिद्ध्योर्निर्विकारः कर्ता सात्विकमुच्यते सात्विक उच्यते मुक्तसङ्गो नहं वादे धीर्त्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सु लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानामशेषेण पृथक्त्वेन धनञ्जय बुद्धिर्भेदधृतेश्चैव गुणतत्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जयः प्रवृत्तिं च निवृत्तिं च कार्याकारे भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी प्रवृत्तिं च निवृत्तिं च कार्याकारे भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी एया धर्ममधर्मं च
कार्यकाचाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथार्थवत् प्रजानाति बुद्धिः सा पार्थ सा राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियः योगेन व्यभिचारिण्या धृति सा पार्थ सात्विकी यया धृत्या यया धारयते मनः प्राणेन्द्रियक्रियः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयति अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थराजसी यया तु धर्मकामार्थान् धृत्या धारयति अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थराजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं तु इदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति सुखं तु इदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम् यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगा यद्यग्रे मृतोपमं विषयेन्द्रियसंयोगाद्यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं परिणामे विषमिव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः. So thank you very much. This is Govind Sharan Upadhyaya. I continually helping people to recite Srimad Bhagavad Gita in Sanskrit. If you really sincere to learn Sanskrit slokas of Srimad Bhagavad Gita or other in other literature, you have to follow the
screen and follow word by word or letter by letter. Pronunciation can be differences, okay? But right pronunciation is exact same. So pronunciation lyrics can be differences, but the pronunciation, for example, if I say Sattvam, it is Sattvam. Huh? So I think you people learning Srimad Bhagavad Gita. It's a free of cost. You can download it, and even you can use at your schools, other any congress, or other, even though in your household life. Thank you very much. Jai Shri Krishna.